अथ श्रीतुलसी अष्टोत्तरशतनामावलिः ॐ तुलसी नमः ॐ नन्दिन्यै नमः ॐ देव्यै नमः ॐ शिखिन्यै नमः ॐ धारिण्यै नमः ॐ धात्रे नमः वित्र्यै नमः ॐ सत्यसान्धाय नमः ॐ कालहारिण्ये नमः ॐ ॐ देवगीताये नमः ॐ द्रवीयस्यै नमः ॐ पद्मिन्य नमः सीताये नमः क्मिण्यै नमः ॐ प्रियभूषणाय नमः ॐ श्रेयस्यै नमः ॐ श्रीमत्यै नमः ॐ गौर्यै नमः ॐ गौतमचर्चितायै नमः ॐ त्रेतायै नमः ॐ त्रिपथगायै नमः ओम त्रिपादाये नमः ओम त्रैमूर्त नमः ओम जगत्प्रयाय नमः ओम त्रासिन्ये नमः ओम गोत्रिन्ये नमः ओम गात्राये नमः ओम गात्रियाय नमः ओम गर्भवारिण्ये नमः ओम शोभनाये नमः ओम समाये नमः ओम द्विरदाये नमः ओम आराध्ये नमः ओम यज्ञ विद्याये नमः ओम महाविद्याये नमः ओम गुह्य विद्याये नमः ओम कामाक्षे नमः ओम कुलाये नमः ओम श्रिये नमः ओम भूमे नमः ओम भवित्रे नमः ओम सावित्रे नमः ओम सर्ववेद विदाय नमः ओम शंखिन्ये नमः ओम चक्रिन्ये नमः ओम चपलेक्षणाये नमः ओम पीतांबराये नमः ओम प्रोतसोमाये नमः ॐ सौरसायै नमः ॐ आक्षिण्यै नमः ॐ अम्भायै नमः ॐ सरस्वत्यै नमः ॐ संश्रयाय नमः ॐ सर्वदेवत्यै नमः ॐ विश्वाश्रयायै नमः ॐ सुगन्धिन्यै नमः ॐ सुवासनायै नमः ॐ वरदायै नमः ओम सुश्रूणीय नमः ओम चंद्रभागायै नमः ओम यमुनाप्रियायै नमः ओम कावेर्यै नमः ओम मणिकर्णिकायै नमः ओम अर्चिण्यै नमः ओम स्थायिन्यै नमः ओम दानप्रदायै नमः ओम धनवत्त्यै नमः ओम शौच्यमानसायै नमः ओ श्रेयस्म ओं प्रीतिचिते नमः ओम ओं नमः ओम अकृत्ये नमः ओम आविर्भूत्ये नमः ओम प्रभाविन्ये नमः ओम ग्य नमः ओम स्वर्गिन्ये नमः ओम गदाये नमः ओम वेद्याये नमः ओम प्रभाये नमः ॐ सारस्यै नमः ॐ सरसिवासाय नमः ॐ सरस्वत्यै नमः ॐ शरावत्यै नमः ॐ रसिन्यै नमः ॐ ब्रह्मप्रयायै नमः ॐ काळिन्यै नमः ॐ श्रेयोवत्यै नमः ॐ यमायै नमः ॐ श्यामसुन्दराय नमः ॐ रत्नरूपिण्यै नमः ॐ शमनिधिन्ये नमः ॐ शनन्दाय नमः ॐ शतद्युतये नमः ॐ शीतकण्ठाय नमः ॐ प्रयाये नमः ॐ दात्रे नमः ॐ श्रीवृन्दावन्ये नमः ॐ कृष्णाय नमः ॐ भक्तवत्सलाय नमः ॐ गोपिकाक्रीडाय नमः य नमः ॐ अमृतरूपिण्यै नमः ॐ भूम्यै नमः ॐ श्रीकृष्णकान्ताय नमः इति श्रीतुलसी अष्टोत्तरशतनामावळि सम्पूर्णम्